Naraniam chapter 88. प्रागेर्वाचार्यपुत्रा हृतिनिशमनया स्वीयषट्सूनुवीक्षां काङ्क्षन्त्या मातुरुक्त्या सुतलभुवि बलिं प्राप्यतेनार्पितां स्त्वं धातुशापाद्हिरण्यान् वितकशिपु भवान् शौरिजान् कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपदमनयथा पूर्वपुत्रान् मरीचेः श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाश्वं नृपतिं च भक्तिपूर्णं युगपत्वमनुग्रहीतु कामो मिथिलां प्रापिततापसैः समेतः गच्छन् द्विमूर्तिरुभयोर्युगपन्निकेतम् एकेन भूरि विभवैर्विहितोपचारः अन्येन तद्दिनभृतैश्च फलौदनाद्यैः तुल्यं प्रसेदिथ ददात च मुक्तिमाभ्याम् भूयो तद्वारवत्यां द्विजतनयमृतिं तत्प्रलापानपि त्वं को वा दैवं निरुन्द्यात् इति किल कथयन् विश्ववोढाप्यसोढाः जिष्णोर्गर्वं विनेतुं त्वयि मनुजधिया कुण्ठिताञ्चास्य बुद्धिं तत्त्वारूढां विधातुं परमतमपदप्रेक्षणेनेति मन्ये नष्टाष्टास्य पुत्राः पुनरपि तव तूपेक्षया कष्टवादः स्पष्टो जातो जनानाम् अथ तदवसरे द्वारकाम् आरपार्थः मैत्र्या तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्यप्ररोदं श्रुत्वा चक्रे प्रतिज्ञाम् अनुपरतसुत सन्निवेक्ष्ये कृशानुम् मानीसत्वामपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः रुन्धानसूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे याम्यामैन्द्रीं तथान्या सुरवरनगरीर्विद्यया साध्य सद्यो मोघोद्योगपतिष्यन् हुतभुजि भवता सस्मितं वारितोऽभूत् सार्धं तेन प्रतीचीं दिशमतिजविना स्यन्दनेनाभियातो लोकालोकं व्यतीतस्तिमिरभरमतो चक्रधाम्ना निरुन्धन् चक्रां शुक्लिष्टदृष्टिं स्थितमथ विजयं पश्य पश्येति वारां पारे त्वं प्राददर्श किमपि हि तमसां दूरदूरं पदं ते तत्रासीनं भुजङ्गाधिपशयनतले दिव्यभूषायुधाद्यैः आवीतं पीतचेलं प्रतिनवजलदश्यामलं श्रीमदङ्गं मूर्तीनामीशितारं परमिह तिसृणाम् एकमर्थं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसहितो नेमितक्षेमरूपम् युवां मामेव द्वौ अधिकविवृतान्तर्हिततया विभिन्नौ सन्दृष्टुं स्वयमहमहर्षं द्विजसुतान् नयेतं द्रागेतान् इति खलु वितीर्णान् पुनरमून् द्विजायादायादा प्रणुतमहिमा पाण्डुजनुषा एवं नानाविहारैर्जगदभिरमयन् वृष्णिवंशं प्रपुष्णन् ईजानो यज्ञभेदैरतुलविरतिभिः प्रीणयन्नेण नेत्राः भूभारक्षे पदम्भात् पदकमलजुषां मोक्षणायावतीर्णः पूर्णं ब्रह्मैव साक्षात् यदुषु मनुजतारूषितस्त्वं व्यलासीः प्रायेण द्वारवत्याम् आवृतदयितदा नारदस्त्वार्द्रसार्द्रः तस्माल्लेभे कदाचित्
खलु सुकृतनिधिस्त्वत्पिता तत्त्वबोधं भक्तानामग्रयायी स च खलु मतिमान् उद्भवस्त्वत्त एव प्राप्तो विज्ञानसारं स किल जनहितायाधुनास्ते बदर्याम् सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्द्रभीति स्नेहद्वेषानुराग प्रभृतिभिरतुलैराश्रमैर्योगवेदैः आर्तिं तीर्त्वा समस्ताम् अमृतपदमगुः सर्वतः सर्वलोकाः सत्वं विश्वार्तिशान्त्यै पवनपुरपते भक्तिपूर्त्यै च भूयाः। नारायण अखिलगुरो भगवन्नमस्ते।